అమెరికాలోని క్లీవ్లాండ్లో ఉన్న శివవిష్ణు టెంపుల్లో హోలీ సందర్భంగా ఈరోజు కామదహనం కార్యక్రమాన్ని పురోహితులు శాస్త్రోక్తంగా నిర్వహిస్తున్నారు. చూద్దాం రండి. બધા ભગવાન નું સ્મરણ કરજો. બધા સ્ટોરી ખબર જ છે આપણે, રાઈટ? એવરી નો એવરી વન નોઝ સ્ટોરી. વી જસ્ટ ડુ કીપ યોર માઇન્ડ પ્રેયરફુલ એન્ડ જસ્ટ ચેન્ટિંગ મંત્ર ઓમ નમો નારાયણ. વી આર ચેન્ટિંગ ધ નારાયણ ઉપનિષદમ. સો જસ્ટ વી પ્રે ટુ લોર્ડ વિષ્ણુ ટુ ઓલ અવર ઓબ્સ્ટિકલ્સ, રિમૂવ ઓલ ઓબ્સ્ટિકલ્સ એન્ડ ગેટ સુખ એન્ડ શાંતિ શબ્દ પ્રાપ્ત હો જાય. ચલો રાઈટ. ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै. ॐ शान्ति शान्ति शान्तिः. ॐमथ पुरुषो हवै नारायणो कामदासि जयेति. नारायणात्राणो जायते मनः सर्वेन्द्रियाणि च. खं वायुर्ज्योतिराप पृथिवी विश्वस्य धारिणी. नारायणात् ब्रह्मा जायते. नारायणारुद्रो जायते. नारायणादिन्द्रो जायते. नारायणात् प्रजापतये प्रजायन्ते. नारायणाद्वादशादित्या रुद्रावसव सर्वाणि छन्दाघोषे. नारायणदेवषु उत्पद्यन्ते. नारायणे प्रवर्तन्ते. नारायणे प्रणीयन्ते. ॐ अथ नित्यो नारायणः. ब्रह्मा नारायणः. शिवश्च नारायणः. शकरश्च नारायणः. यावा पृथिव्यौ च नारायणः. आलश्च नारायणः. इषश्च नारायणः. ऊर्ध्वश्च नारायणः. अधश्च नारायणः. अन्तर्बहिश्च नारायणः. नारायण एवेदभूं सर्वं यदभूतं यस्य भव्यं. निष्फलो निरञ्जनो निर्विकल्पो निराख्यातशुद्धो देवैको नारायणः. नद्वितीयो अस्ति कश्चित् एवं वेद. स विष्णुरेव बोधि. स विष्णुरेव बोधि. ओमित्यग्रे व्याहरे. नमैति पश्चाद. नारायणायेति परिष्टाद. ओमित्येकाक्षरं. नमैति द्वे अक्षरे. नारायणायेति पञ्चाक्षराणि. यदद्वै नारायणस्याष्टाक्षरं पदम्. यो ह वै नारायणाब्रह्मध्येति. अनुब्रुव सर्वमायुरेति. विन्दते प्राजापत्यगोरायस्कोशं गोपत्यं. ततो सर्वमश्रुते ततोमश्रुत इति. य एवं वेद. प्रत्यगानन्दं ब्रह्मभूतप्रणवस्वरूपम्. अकार उकारमकार इति. काले कदा समभरसदे. यमुक्त्वा मुखले योगी जन्मसंसारबन्धनात्. ॐ नमो नारायणाय इति मन्त्रोपासकः. वैकुण्ठो न लोकं गमिष्यति. यदिदं ब्रह्मपुण्डरीकं विज्ञानघनम्. तस्मात्मात्रं ब्रह्मण्यो देवकीपुत्रो ब्रह्मण्यो मधुसूदनं. प्रभूतस्तमेकं नारायणं. कारणरूपमकारफलं. सर्वेदपारायण पुण्यं लभते. नारायण सायुज्यमस्तु मा विद्विषावहै. ॐ शान्ति शान्ति शान्तिः. ये तो नहीं बोला ना तुम्हें. हाथ कट दे. कैसे? आ जाएगा. लाइक.
ओम उदासन्ये नमो नमः गंधान धारयामि खाली हाथ लगाए मनो इतने बुद्ध आ जाए ओम उदासन्ये नमो नमः गंधान धारयामि उदासन्ये नमो नमः स्वाहा समर्पयामि उदासन्ये नमो नमः ओम समर्पयामि एंगल को तो मेरा बंदे याद करी ये अपने जाने भी पाने याद करता हूँ अरे नो हाँ नहीं Everyone join, everyone please.
events, stories, jokes, music, and many more. Bye!